अथाष्टपञ्चाशः सर्गः। प्रत्याश्वस्तो यदा राजा मोहात् प्रत्यागतस्मृतिः तदा जुहाव तम् सूतम् रामवृत्तान्तकारणात्। तदा सूतो महाराज कृताञ्जलिरुपस्थितः राममेवानुशोचन्तम् दुःखशोकसमन्वितम् वृद्धम् परमसन्तप्तम् नवग्रहमिव द्विपम् विनिश्वसन्तम् ध्यायन्तमस्वस्थमिव कुञ्जरम्। राजा तु रजसा सूतम् ध्वस्ताङ्गम् समुपस्थितम् अश्रुपूर्णमुखम् दीनमुवाच परमार्तवत् खनु वत्स्यति धर्मात्मा वृक्षमूलमुपाश्रितः सोऽत्यन्तसुखितः सूत किमशिष्यति राघवः दुःखस्यानुचितो दुःखम् सुमन्त्रशयनोचितः भूमिपालात्मजो भूमौ शेते कथमनाथवत् यम् याम् तमनुयान्ति स्म पदातिरथकुञ्जराः स वत्स्यति कथम् रामो विजनम् वनमाश्रितः व्यालैर्मृगैराचरितम् कृष्णसर्पनिषेवितम् कथम् कुमारौ वैदेह्या सार्धम् वनमुपाश्रितौ सुकुमार्या तपस्विन्या सुमन्त्रसह सीतया राजपुत्रौ कथम् पादैरवरुह्य रथाद्गतौ सिद्धार्थः खलु सूतत्वम् येन दृष्टौ ममात्मजौ वनान्तम् प्रविशन्तौ तावश्विनाविव मन्दरम् किमुवाच वचो रामः किमुवाच च लक्ष्मणः सुमन्त्रवनमासाद्य किमुवाच च मैथिली आसितम् शयितम् भुक्तम् सूतरामस्य कीर्तया जीविष्याम्ययमेतेन ययातिरिव साधुषु इति सूतो नरेन्द्रेण चोदितः सज्जमानया उवाच वाचा राजानम् सबाष्परिबद्धया अब्रवीन्मे महाराज धर्ममेवानुपालयन् अञ्जलिम् राघवः कृत्वा शिरसाभिप्रणम्य च सूतमद्वचनात्तस्य तातस्य विदितात्मनः शिरसा वन्दनीयस्य वन्द्यौ पादौ महात्मनः सर्वमन्तःपुरम् वाच्यम् सूतमद्वचनात्मया आरोग्यमविशेषेण यथार्हमभिवादनम् माता च मम कौसल्या कुशलम् चाभिवादनम् अप्रमादम् च वक्तव्या ब्रूयाश्चैनामिदम् वचः धर्मनित्या यथा कालमज्ञकारपरा भव देवि देवस्य पादौ च देववत्परिपालय अभिमानम् च मानम् च त्यक्त्वा वर्तस्व मातृषु अनुराजानमार्याम् च कैकेयीमम्बकारय कुमारे भरते वृत्तिर्वर्तितव्या च राजवत् अप्यज्येष्ठा हि राजानो राजधर्ममनुस्मर भरतः कुशलम् वाच्यो मद्वचनेन च सर्वास्वेव यथा न्यायम् वृत्तिम् वर्तस्व मातृषु वक्तव्यश्च महाबाहुरिक्ष्वाकुकुलनन्दनः नितरम् यौवराज्यस्थो राज्यस्थमनुपालय अतिक्रान्तवया राजा मास्मैनम् व्यपरोरुधः कुमारराज्ये जीवस्व तस्यैवाज्ञा प्रवर्तनात् अब्रवीच्चापि माम् भूयो भृशमश्रूणि वर्तयन् मातेव मम माता ते द्रष्टव्या पुत्रगर्धिनी इत्येवम् माम् महाबाहुर्ब्रुवन्नेव महायशाः रामो राजीवपत्राक्षो भृशमश्रूण्यवर्तयत् लक्ष्मणस्तु सुसङ्क्रुद्धो निःश्वसन् वाक्यमब्रवीत् केनायमपराधेन राजपुत्रो विवासितः राज्ञा तु खलु कैकेय्या लघु चाश्रुत्य शासनम् कृतम् कार्यमकार्यम् वा वयम् येनाभिपीडिताः यदि प्रव्राजितो रामो लोभकारणकारितम् वरदाननिमित्तम् वा सर्वथा दुष्कृतम् कृतम् इदम् तावद्यथा काममीश्वरस्य कृते कृतम् रामस्य तु परित्यागेन हेतुमुपलक्षये असमीक्ष्य समारब्धम् विरुद्धम् बुद्धिलाघवात् जनयिष्यति सङ्क्रोशम् राघवस्य विवासनम् अहम् तावन्महाराजे पितृत्वम् नोपलक्षये भ्राता भर्ता च बन्धुश्च पिता च मम राघवः
सर्वलोकप्रियम् त्यक्त्वा सर्वलोकहिते रतम् सर्वलोकोऽनुरज्येत कथम् चानेन कर्मणा सर्वप्रजाभिरामम् हि रामम् प्रव्रज्य धार्मिकम् सर्वलोकविरोधेन कथम् राजा भविष्यति जानकी तु महाराज निःश्वसन्ती तपस्विनी भूतोपहतचित्तेव विष्ठिता विस्मृता स्थिता अदृष्टपूर्वव्यसना राजपुत्री यशस्विनी तेन दुःखेन रुदती नैव माम् किञ्चिदब्रवीत् उद्वीक्षमाणा भर्तारम् मुखेन परिशुष्यता मुमोच सहसा बाष्पम् प्रयान्तमुपवीक्ष्य सा तथैव रामोऽश्रुमुखः कृताञ्जलिस्थितोऽब्रवील्लक्ष्मणबाहुपालितः तथैव सीता रुदती तपस्विनी निरीक्षते राजरथम् तथैव माम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 58 सर्गः।